ऐं ऐं मरं बं मं हं हं सं सं तं तं पं पं बं बं हं हं सं सं तं तं पं पं झं झं छीं छीं छ्वीं छ्वीं द्रां द्रां द्रीं द्रीं द्रावय द्राव नवोरते भगवते श्रीमते पवित्रजलं जन्मिं सिञ्चामि स्वाहा। तीर्थोत्तम नीरे चीरवार्धिरूपके स्नापयामि जनताताञ्जनां सर्वार्थसिद्धिदाम्। ॐ ह्रीं श्री विश्वादेवीरान्ताञ्जलि स्नान्ति स्वाहा। ॐ ह्रीं श्री विश्वादेवीरान्ताञ्जलि स्नान्ति स्वाहा। श्री जी का अभिषेक करें हमनीक सद जल द्वारा, धुल जाए पाप हमारा। तेरे जे अनंत गुण वाले हैं, ए परम शुद्ध तन वाले हैं, इनके चरणों में वंदन कर सतवारा, फिर करें शुद्ध जलधारा। ओम नमः सिद्धिभ्यः, ओम नमः सिद्धिभ्यः, ओम नमः सिद्धिभ्यः। ओम नवो रिहंताळं नवो सिद्धाळं नवो आर्याळं नवो उज्झायाळं नवो लुषभ्यशाहुळं चित्तारिमंगलम अरिहंतामंगलम सिद्धामंगलम शाहुमंगलम केवली प्रतुधमंगलम। चित्तारि लोत्मा अरिहंता लोत्मा सिद्धा लोत्मा शाहु लोत्मा केवली प्रतुधम लोत्मा चित्तावली शरणं पब्बजामि अरहंति शरणं पब्बजामि सिद्धि शरणं पब्बजामि शाहु शरणं पब्बजामि केवली प्रतुधम शरणं पब्बजामि। श्री वीतरागाय नमः। ओम नमो अर्हते भगवते श्रीमते पार्थिथंकराय द्वादश गण परिष्ठाय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोकमय व्याप्तान संसार चक्रमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय तिलोकवंशकराय सप्त ज्ञानाय सप्त ब्राह्मणी धरणन फणा मंडल मनताय ऋषि यारिका श्राप साहब कर मुच्चतक संगोत्सव नाशनाय घाति कर्म नाशनाय घाति कर्म नाशनाय अबाधम छिंद छिंदे विंदे नृत्युम छिंद छिंदे विंदे अतिकामं छिंद छिंदे विंदे रतिकामं छिंद छिंदे विंदे क्रोधं छिंद छिंदे विंदे अग्निं छिंद छिंदे विंदे सर्वशत्रुभयं छिंद छिंदे विंदे सर्वोपसर्गं छिंद छिंदे विंदे सर्वविघ्नं छिंद छिंदे विंदे सर्वभयं छिंद छिंदे विंदे सर्वराजभयं छिंद छिंदे विंदे सर्वचोरभयं छिंद छिंदे विंदे सर्वदुष्टभयं छिंद छिंदे विंदे सर्वमृगभयं छिंद छिंदे विंदे सर्वात्मचक्रभयं छिंद छिंदे विंदे सर्वपरमन्त्रं छिंद छिंदे विंदे सर्वशूलरोगं छिंद छिंदे विंदे सर्वक्षयरोगं छिंद छिंदे विंदे सर्वकुष्ठरोगं छिंद छिंदे विंदे सर्वक्रूररोगं छिंद छिंदे विंदे सर्वनरमारिं छिंद छिंदे विंदे सर्वगजमारिं छिंद छिंदे विंदे सर्वश्वमारिं छिंद छिंदे विंदे सर्वगोमारिं छिंद छिंदे विंदे सर्वमहिषमारिं छिंद छिंदे विंदे सर्वधान्यमारिं छिंद छिंदे विंदे सर्ववृक्षमारिं छिंद छिंदे विंदे सर्वगुल्मारिं छिंद छिंदे विंदे सर्वपत्रमारिं छिंद छिंदे विंदे सर्वपुष्पमारिं छिंद छिंदे विंदे सर्वफलमारिं छिंद छिंदे विंदे सर्वराष्ट्रमारिं छिंद छिंदे विंदे सर्वदेशमारिं छिंद छिंदे विंदे सर्वविश्वमारिं छिंद छिंदे विंदे सर्वेताल साग्निमयानि छिंद छिंदे विंदे सर्ववेदनीयं छिंद छिंदे विंदे सर्वमोहनीयं छिंद छिंदे विंदे सर्वकर्माष्टकं छिंद छिंदे विंदे। ओम सुदर्शन महाराज मम चक विक्रम तेजोबल सौरि वीर शांतिम कुरु कुरु सर्वजनानंदनम कुरु कुरु सर्वभ्यानंदनम कुरु कुरु सर्वगोकुलानंदनम कुरु कुरु सर्वग्राम नगर खेट करट मट्टम पत्तन दोणमुख सर्वानंदनम कुरु कुरु सर्वलोकानंदनम कुरु कुरु सर्वदेशानंदनम कुरु कुरु सर्वयजमानंदनम कुरु कुरु सर्वं दुःखम आनंदय पच पच कुट कुट शीघ्रं शीघ्रं यत्सुखं तुश्लोकेषु व्याधिविसंवर्तम हव्यं क्षेमं आरोग्यं स्वस्तिरस्तु विधेते। श्री शांतिरस्तु सदास्तु शिवमस्तु सदास्तु जयस्तु सदास्तु नित्यमारुस्तु सदास्तु। अस्माकं शांतिधारा करने वाले आचार्य श्री विद्यासागर मुनिंद्राय आचार्य श्री 108 समय सागर जी महाराज जी समस्त आचार्य संघ समस्त मुनि संघ समस्त हारिका संघ के स्वास्थ्य लाभ हेतु एवं प्रतिदिन शांति धारा करता परिवार श्रीमंत सेठ प्रमोद जी श्रीमती सविता जी पुत्री डॉक्टर प्रीति जी छाया पुत्र अंकुर श्रीमती अंकिता जी श्री अंकित जी श्रीमती मिसैल जी समस्त कोयला परिवार बिलासपुर एवं आज की शांति धारा करता श्रीमान मुकुट बिहारी जैन धर्मेंद्र संदीप नितिन नवीन दक्ष अलवर राजस्थान सा परिवार श्रुति जैन के स्वास्थ्य लाभ हेतु श्री अनिमेश जैन अमरकंटक जन्म दिवस के अवसर पर शांति धारा एवं सुहानी जैन के स्वास्थ्य लाभ हेतु एवं समस्त शांति धारा करने वाले देखने वाले सुनने वाले सर्व परिवार समाज से एवं समस्त अमरकंटक समाज से पुष्टिरस्तु सदास्तु समृद्धिरस्तु। सदास्तु, कल्याणमस्तु सदास्तु, सुखमस्तु सदास्तु, अभिवृद्धिरस्तु सदास्तु, दीर्घायुरस्तु सदास्तु, कुलगोधनानि सदा सन्तु सदास्तु, सद्धर्म श्री बलायुरारोग्य श्री वृद्धिरस्तु सदास्तु। ओम ह्रीं श्रीं क्लीं हरमस्य अवसानद्विद्याय नमो हन्तारं ह्रौं स शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शान्तिनाथाय नमः सर्वपद शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शान्तिनाथाय नमः सर्वपद शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शान्तिनाथाय नमः सर्वपद शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबारं नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबारं नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबारं नमः। छोटे बाबा नमो नमः, छोटे बाबा नमो नमः। आयुर्वल्ली विलासं सकल सुखफलि दीर्घात्तसनल्पं धीरं वीरं गभीरं निरूपम् उपनुत्त तन्नुच्चत्कीतं सिद्धिं वृद्धिं समृद्धिं प्रत्युत्तरणि स्फुरिदुच्चेपितापं कान्तिं शान्तिं समाधिं वितरति जगन्तुता शान्तिधारा इत्येन मन्त्रेण नवग्रां शान्तिगन्धुदग्धारा वर्षिणं सम्पूजिकानां प्रतिपालिकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरुषस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र। छत्रत्रयं तौ विभाति शशाङ्ककान्ति मुचे स्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वम्। ॐ यष्प्रात्यारे छत्रतः स्थापयामि करोमि। दाउदात्ति चलि चामरि चारु शोभं विभ्राजते तव वपुः कलिधोते कान्तं उद्यच्च साङ्ख्य शुचि निर्झरि मुचे स्थितं सुरगिरिविशातिकम्बम्। ॐ यष्प्रात्यारे चतुष्षष्टि चामर स्थापयामि करोमि। सागर जी के चरणों में हम झुका रहे अपना माथा, जिनके जीवन की हर चरिया बन पड़े स्वयं ही नौगाता। जय नागम कावय सुधा कलश जो बिखराते हैं गली गली, जिनके दर्शन को पा करके खिलते मुरझाई हृदय कली। भावों के निर्मल सरिता में अवगाहन करने आया हूँ, मेरा सारा दुख दर्द हरो यह अर्घ भेंटने लाया हूँ। हे तपो मूर्ति हे आराधा हे योगीश्वर हे महासन, यह भक्त कामना देख सके युग युग तक आगामी वदन। ओम परम पूज्याचार्य स्वर्ण विद्यासन वंदाय अनक्ताप्ताय अनुपाम ते स्वाहा। जिनकी चर्या में चर्चा में श्री मूलाचार समाया है, श्री शांति वीर शिव ज्ञान तथा विद्या सागर जी से पाया है। जयवंत रहो इस धरती पर हम भक्तों का उद्धार करो, आचार्य समय सागर गुरुवर वसुद्रव्य अर्घ स्वीकार करो। ओम परम पूज्याचार्य स्वर समय सागर जी महाराज साक्षात खुद राम विराजमान, जो भी आचार्य जो भी महाराज जहाँ विराजमान तुम सबके चरणों में मेरा मन वचन काय से जल फला दीर्घम ते स्वाहा।